एकविंशः सर्गः रावणनिराकरणम्। तस्य तद्वचनं श्रुत्वा सीता रौद्रस्य रक्षसः आर्तादीनस्वरादीनं प्रत्युवाच शनैर्वचः। दुःखार्ता रुदती सीता वेपमाना तपस्विनी, चिन्तयन्ती वरारोहा पतिमेव पतिव्रता। तृणमन्तरतः कृत्वा प्रत्युवाच शुचिस्मिता, निवर्तय मनोमत्तः स्वजने क्रियतां मनः। न मां प्रार्थयितुं युक्तं सुसिद्धिमिव पापकृत्। अकार्यं न मया कार्यम् एकपत्न्या विगर्हितं। कुलं सम्प्राप्तया पुण्यं कुले महति जातया। एवमुक्त्वा तु वैदेही रावणं त्वं यशस्विनी, राक्षसं पृष्ठतः कृत्वा भूयो वचनमब्रवीत्। नाहमौपयिकी भार्या परभार्या सती तव, साधु धर्ममवेक्षस्व साधु साधु व्रतं चर। यथा तव तथान्येषां दारारक्ष्या निशाचर। आत्मानमुपमां कृत्वा स्वेषु दारेषु रम्यताम्, अतुष्टं स्वेषु दारेषु चपलं चलितेन्द्रियं। नयन्ति निकृतिप्रज्ञं परदाराः पराभवम्। इह सन्तो न वासन्ति सतो वा नानुवर्तसे। तथा हि विपरीता ते बुद्धिराचारवर्जिता। वचो मिथ्या प्रणीतात्मा पथ्यमुक्तं विचक्षणैः। राक्षसानामभावाय त्वं वा न प्रतिपद्यसे। अकृतात्मानमासाद्य राजा न मनये रथं। समृद्धानि विनश्यन्ति राष्ट्राणि नगराणि च। तथेयं त्वां समासाद्य लङ्का रत्नौघसङ्कुला। अपराधात् त्ववैकस्य न चिराद्विनशिष्यति। स्वकृतैर्हन्यमानस्य रावणादीर्घदर्शिनः अभिनन्दन्ति भूतानि विनाशे पापकर्मणः। एवं त्वां पापकर्माणं वक्ष्यन्ति निकृता जनाः। तिष्ठ्यैतद्व्यसनं प्राप्तो रौद्र इत्येव हर्षिताः। शक्या लोभयितुं नाहम् ऐश्वर्येण धनेन वा। अनन्या राघवेणाहं भास्करेण प्रभायता। उपधाय भुजं तस्य लोकनाथस्य सत्कृतं। कथं नामोपदास्यामि भुजमन्यस्य कस्यचित्। अहमौपयिकी भार्या तस्यैव वसुधापतेः। व्रतस्नातस्य धीरस्य विद्येव विदितात्मनः। साधु रावण रामेण मां समानय दुःखितां। वने वाशितया सार्धं करेन्वेव गजाधिपम्। मित्रमौपयिकं कर्तुं रामस्थानं परीप्सता। वधं चानिच्छता घोरं त्वयासौ पुरुषर्षभः। विदितः स हि धर्मज्ञः शरणागतवत्सलः। तेन मैत्री भवतु ते यदि जीवितुमिच्छसि। प्रसादयस्व त्वं चैनं शरणागतवत्सलं। मां चास्मै प्रयतो भूत्वा निर्यातयितुमर्हसि। एवं हि ते भवेत् स्वस्ति सम्प्रदाय रघुत्तमे। अन्यथा त्वं हि कुर्वाणः वधं प्राप्स्यसि रावण। वर्जयेत् वज्रमुत्सृष्टं वर्जयेदन्तकश्चिरम्। त्वद्विधं तु न संक्रुद्धो लोकनाथः स राघवः। रामस्य धनुषः शब्दं श्रोष्यसि त्वं महास्वनं। शतक्रतुविसृष्टस्य निर्घोषमशनोरिव। इह शीघ्रं सुपर्वाणो ज्वलितास्यायिवोरगाः। इषवो निपतिष्यन्ति रामलक्ष्मणलक्षणाः। रक्षांसि परिनिघ्नन्तः पुर्यामस्यां समन्ततः। असम्पातं करिष्यन्ति पतन्तः कङ्कवाससः। राक्षसेन्द्रमहासर्पान् स रामगरुडो महान्। उद्धरिष्यति वेगेन वैनतेय इवोरगान्। अपनेष्यति मां भर्ता त्वत्तः शीघ्रमरिन्दमः। असुरेभ्यः श्रियं दीप्तां विष्णुस्त्रिभिरिव क्रमैः। जनस्थाने हतस्थाने
निहते रक्षसाम्बले अशक्तेन त्वया रक्षः कृतमेतदसाधु वै आश्रमं तु तयोः शून्यं प्रविश्य नरसिंहयोः गोचरं गतयोर्भ्रात्रोः अपनीता त्वयाधम न हि गन्धमुपाग्राय रामलक्ष्मणयोस्त्वया शक्यं सन्दर्शने स्थातुं शुना शार्दूलयोरिव तस्य ते विग्रहेताभ्यां युगग्रहणमस्थिरं वृत्रस्येवेन्द्रबाहुभ्यां बाहोरेकस्य निग्रहः क्षिप्रं तव स नाथो मे रामः सौमित्रिणा सह तोयमल्पमिवादित्यः प्राणानादास्यते शरैः गिरिं कुबेरस्य गतोपधाय वा सभां गतो वा वरुणस्य राज्ञः असंशयं दाशरथेर्न मोक्ष्यसे महाद्रुमः कालहतो शनेरिव। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 21 सर्गः।